श्री अपामार्जनस्तोत्रम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्ताम् सदा हृदि। शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये। श्रीदाल्भ्य उवाच भगवान् प्राणिनः सर्वे विषरोगाद्युपद्रवैः दुष्टग्रहाभिघातैश्च सर्वकालमुपद्रुताः आभिचारिककृत्याभिः स्पर्शरोगैश्च दारुणैः सदा सम्पीड्यमानास्तु तिष्ठन्ति मुनिसत्तम। केन कर्म विपाकेन विषरोगाद्युपद्रवाः न भवन्ति नृणाम् तन्मे यथावद्वक्तुमर्हसि। श्रीपुलस्त्य उवाच व्रतोपवासैर्यैर्विष्णुः नान्यजन्मनि तोषितः ते नरा मुनिशार्दूल विषरोगादिभागिनः। यैर्न तत्प्रवणम् चित्तम् सर्वदैव नरैः कृतम् विषज्वरग्रहाणान्ते मनुष्याद्दाल्भ्यभागिनः। आरोग्यम् परमामृद्धिम् मनसा यद्यदिच्छति तत्तदाप्नोत्यसन्दिग्धम् परत्राच्युततोषकृत्। नाधीन् प्राप्नोति न व्याधीन् विषग्रहनिबन्धनम् कृत्या स्पर्शभयम् वापि तोषिते मधुसूदने। सर्वदुःखशमस्तस्य सौम्यास्तस्य सदाग्रहाः देवानामपि तुष्ट्यै स यस्य तुष्टो जनार्दनः। यः समः सर्वभूतेषु यथात्मनि तथा परे उपवासादिदानेन तोषिते मधुसूदने। तोषकास्तस्य जायन्ते नराः पूर्णमनोरथाः अरोगाः सुखिनो भोगान् भोक्तारो मुनिसत्तम। न तेषाम् शत्रवो नैव स्पर्शरोगादिभागिनः ग्रहरोगादिकम् वापि पापकार्यम् न जायते। अव्याहतानि कृष्णस्य चक्रादीन्यायुधानि च रक्षन्ति सकलापद्भ्यो येन विष्णुरुपासितः। श्रीदाल्भ्य उवाच अनाराधितगोविन्दाः ये नरा दुःखभागिनः तेषाम् दुःखाभिभूतानाम् यत्कर्तव्यम् दयालुभिः। पश्यद्भिः सर्वभूतस्थम् वासुदेवम् महामुने समदृष्टिभिरीशेषम् तन्मम ब्रूह्य शेषतः। श्रीपुलस्त्य उवाच श्रोतुकामोऽसि वैदाल्भ्य शृणुष्व सुसमाहितः। अपामार्जनकम् वक्ष्ये न्यासपूर्वमिदम् परम्। ॐ नमो भगवते वासुदेवाय सर्वक्लेशापहन्त्रे नमः। अथ न्यासः। अस्य श्रीमदपामार्जनस्तोत्रमहामन्त्रस्य श्रीपुलस्त्यो भगवान् ऋषिः। अनुष्टुप्छन्दः। श्रीवाराह नारसिंह वामन विष्णुसुदर्शना देवताः हरामुकस्य दुरितमिति बीजम् अच्युतानन्त गोविन्देति शक्तिः ज्वलत्पावकलोचनेति कीलकम् वज्रायुधनखस्पर्शेति कवचम्
श्रीवाराह नारसिंह वामन विष्णु सुदर्शन प्रसाद सिद्ध्यर्थे जपे विनियोगः ध्यानम् अथ ध्यानम् प्रवक्ष्यामि सर्वपापप्रणाशनम् वराहरूपिणम् देवम् संस्मरन् अर्चयेज्जपेत् जलौघधाम्नः सचराचराधरा विषाणकोट्याखिलविश्वरूपिणा समुद्धृता येन वराहरूपिणा समे स्वयम्भूर्भगवान् प्रसीदतु चञ्चच्चन्द्रार्धदंष्ट्रम् स्फुरदुरुरदनम् विद्युदुद्योतजिह्वम् गर्जत्पर्जन्यनादम् स्फुरितरविरुचिम् चक्षुरक्षुद्ररौद्रम् त्रस्ताशाहस्तियूथम् ज्वलदनलसटा केसरोद्भासमानम् रक्षो रक्ताभिषिक्तम् प्रहरति दुरितम् ध्यायताम् नारसिंहम् अतिविपुलसुगात्रम् रुक्मपात्रस्थमन्नम् सललितदधिखण्डम् पाणिना दक्षिणेन कलशममृतपूर्णम् वामहस्ते दधानम् तरति सकलदुःखम् वामनम् भावयेत्यः विष्णुम् भास्वत्किरीटाङ्गदवलयगळा कल्पहारोज्ज्वलाङ्गम् श्रोणीभूषा सुवक्षो मणिमकुटमहाकुण्डलैर्मण्डिताङ्गम् हस्तोद्यच्छङ्खचक्राम्बुजगदममलम् पीतकौशेयमाशा विद्योतद्भासमुद्यद्दिनकरसदृशम् पद्मसंस्थम् नमामि कल्पान्तार्कप्रकाशम् त्रिभुवनमखिलम् तेजसा पूरयन्तम् रक्ताक्षम् पिङ्गकेशम् रिपुकुलदमनम् भीमदंष्ट्राट्टहासम् शङ्खम् चक्रम् गदाब्जम् पृथुतरमुसलम् शूलपाशाङ्कुशाग्नीन् बिभ्राणम् दोर्भिराद्यम् मनसि मुररिपुम् भावये चक्रसंज्ञम् ॐ नमः परमार्थाय पुरुषाय महात्मने अरूपबहुरूपाय व्यापिने परमात्मने निष्कल्मषाय शुद्धाय ध्यानयोगरताय च नमस्कृत्य प्रवक्ष्यामि यत्र सिद्ध्यतु मे वचः नारायणाय शुद्धाय विश्वेशायेश्वराय च अच्युतानन्त गोविन्द पद्मनाभाय सौहृदे ऋषिकेशाय कूर्माय माधवायाच्युताय च दामोदराय देवाय अनन्ताय महात्मने जनार्दनाय कृष्णाय उपेन्द्रश्रीधराय च त्रिविक्रमाय रामाय वैकुण्ठाय हराय च प्रद्युम्नायानिरुद्धाय पुरुषोत्तमते नमः योगीश्वराय गुह्याय गूढाय परमात्मने भक्तप्रियाय देवाय विश्वक्सेनाय शार्ङ्गिणे अधोक्षजाय दक्षाय मत्स्याय मधुहारिणे वराहाय नृसिंहाय वामनाय महात्मने वराहेश नृसिंहेश वामनेश त्रिविक्रम हयग्रीवेश सर्वेश ऋषिकेश हराशुभम् अपराजितचक्राद्यैश्चतुर्भिः परमाद्भुतैः अखण्डितानुभावैस्त्वम् सर्वदुष्टहरो भव हरामुकस्य दुरितम् दुष्कृतम् दुरुपोषितम् मृत्युबन्धार्थिभयदमरिष्टस्य च यत्फलम् परमध्वानसहितम् प्रयुक्तम् चाभिचारिकम्
गरस्पर्शमहारोगान् प्रयुक्तान् त्वरया हर। ॐ नमो वासुदेवाय नमः कृष्णाय शार्ङ्गिणे नमः पुष्करनेत्राय केशवायादिचक्रिणे नमः कमलकिञ्जल्कपीतनिर्मलवाससे महाहवरिपुस्कन्ध घृष्टचक्राय चक्रिणे दंष्ट्राग्रेण क्षितिधृते त्रयीमूर्तिमते नमः महायज्ञवराहाय शेषभोगोपशायिने तप्तहाटककेशान्तज्ज्वलत्पावकलोचन वज्रायुधनखस्पर्श दिव्यसिंह नमोऽस्तु ते काश्यपायातिह्रस्वाय ऋग्यजुस्साममूर्तये तुभ्यम् वामनरूपाय क्रमतेगाम् नमो नमः वराहाशेषदुष्टानि सर्वपापफलानि वै मर्दमर्दमहादंष्ट्र मर्दमर्द च तत्फलम् नरसिंहकराळास्य दन्तप्रान्तोज्ज्वलानन भञ्ज भञ्ज निनादेन दुष्टान्यस्यार्तिनाशन ऋग्यजुस्सामरूपाभिर्वाग्भिर्वामरूपधृक् प्रशमम् सर्वदुष्टानाम् नयत्वस्य जनार्दनः कौबेरन्ते मुखम् रात्रौ रौद्रम् सौम्यम् मुखम् दिवा ज्वरान् मृत्युभयम् घोरम् विषम् नाशयते ज्वरम् त्रिपाद्भस्मप्रहरणस्त्रिशिरा रक्तलोचनः समे प्रीतः सुखम् दद्यात् सर्वमयपतिज्वरः आद्यन्तवन्तः कवयः पुराणाः सन्मार्गवन्तो ह्यनुशासितारः सर्वज्वरान् घ्नन्तु ममानिरुद्ध प्रद्युम्न सङ्कर्षण वासुदेवाः ऐकाहिकम् द्व्याहिकम् च तथा त्रिदिवसज्वरम् चातुर्थिकम् तथात्युग्रम् तथैव सततज्वरम् दोषोत्थम् सन्निपातोत्थम् तथैवागन्तुकम् ज्वरम् शमम् न याशु गोविन्द छिन्धि छिन्ध्यस्य वेदनम् नेत्रदुःखम् शिरोदुःखम् दुःखम् चोदरसम्भवम् अतिश्वासमनुच्छ्वासम् परितापम् सवेपथुम् गुदघ्राणाङ्घ्रिरोगांश्च कुक्षिरोगम् तथा क्षयम् कामालादींस्तथा रोगान् प्रमेहांश्चातिदारुणान् भगन्धरातिसारांश्च मुखरोगाम् सवल्गुलिम् अश्मरीम् मूत्रकृत्स्रम् च रोगानन्यांश्च दारुणान् ये वातप्रभवा रोगाः ये च पित्तसमुद्भवाः कफोद्भवाश्च ये रोगाः ये चान्ये सान्निपातिकाः आगन्तुकाश्च ये रोगाः लूटादिस्फोटकादयः सर्वे ते प्रशमम् यान्तु वासुदेवापमार्जनात् विलयम् यान्तु ते सर्वे विष्णोरुच्चारणेन च क्षयम् गच्छन्तु चाशेषाश्चक्रेणाभिहता हरेः अच्युतानन्त गोविन्द विष्णो नारायणामृत रोगान् मे नाशयाशेषान्नाशु धन्वन्तरे हरे अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकला रोगाः सत्यम् सत्यम् वदाम्यहम् सत्यम् सत्यम् पुनः सत्यम् उद्धृत्य भुजमुच्यते वेदाच्छास्त्रम् परम् नास्ति न दैवम् केशवात् परम्
स्थावरम् जङ्गमम् चापि कृत्रिमम् चापि यद्विषम् दन्तोद्भवम् नखोद्भूतमाकाशप्रभवम् विषम् लूतादिस्फोटकम् चैव विषमत्यन्तदुस्सहम् शमम् नयतु तत्सर्वम् कीर्तितोऽस्य जनार्दनः ग्रहान् प्रेतग्रहांश्चैव तथा वैनायिकग्रहान् वेतालांश्च पिशाचांश्च गन्धर्वान् यक्षराक्षसान् शाकिनीपूतनाद्यांश्च तथा वैनायिकग्रहान् मुखमण्डलिकान् क्रूरान् रेवतीन् वृद्धरेवतीन् वृश्चिकाख्यान् ग्रहांश्चोग्रान् तथा मातृगणानपि बालस्य विष्णोश्चरितम् हन्तु बालग्रहानिमान् वृद्धानाम् ये ग्रहाः केचित् ये च बालग्रहाः क्वचित् नरसिंहस्य ते दृष्ट्या दग्धा ये चापि यौवने सटाकराळवदनो नरसिंहो महारवः ग्रहानशेषान् निःशेषान् करोतु जगतो हितः नरसिंह महासिंह ज्वालामालोज्ज्वलानन ग्रहानशेषान् निःशेषान् खादाग्निलोचन ये रोगाः ये महोत्पाताः यद्विषम् ये महोरगाः यानि च क्रूरभूतानि ग्रहपीडाश्च दारुणाः शस्त्रक्षते च ये दोषाः ज्वालाकर्दमकादयः यानि चान्यानि दुष्टानि प्राणिपीडाकराणि च तानि सर्वाणि सर्वात्मन् परमात्मन् जनार्दन किञ्चित् रूपम् समास्थाय वासुदेवास्य नाशय क्षिप्त्वा सुदर्शनम् चक्रम् ज्वालामालातिभीषणम् सर्वदुष्टोपशमनम् कुरु देववराच्युत सुदर्शनमहाचक्र गोविन्दस्य करायुध तीक्ष्णपावकसङ्काश कोटिसूर्यसमप्रभ त्रैलोक्यकर्ता त्वम् दुष्टदृप्तदानवदारण तीक्ष्णधारमहावेग छिन्धि छिन्धि महाज्वरम् छिन्धिपातम् च लूतम् च छिन्धि घोरम् महद्भयम् कृमिम् दाहम् च शूलम् च विषज्ज्वालाम् च कर्दमान् सर्वदुष्टानि रक्षांसि क्षपयारि विभीषण प्राच्याम् प्रतीच्याम् दिशि च दक्षिणोत्तरयोस्तथा रक्षाम् करोतु भगवान् बहुरूपी जनार्दनः परमात्मा यथा विष्णुर्वेदान्तेष्वभिधीयते तेन सत्येन सकलम् दुष्टमस्य प्रशाम्यतु यथा विष्णुर्जगत्सर्वम् स देवासुरमानुषम् तेन सत्येन सकलम् दुष्टमस्य प्रशाम्यतु यथा विष्णौ स्मृते सद्यः संक्षयम् यान्ति पातकाः तेन सत्येन सकलम् दुष्टमस्य प्रशाम्यतु यथा यज्ञेश्वरो विष्णुर्वेदान्तेष्वभिधीयते तेन सत्येन सकलम् यन्मयोक्तम् तथास्तु तत् शान्तिरस्तु शिवम् चास्तु ऋषिकेशस्य कीर्तनात् वासुदेवशरीरोत्थैः कुशैः सम्मार्जितम् मया अपामार्जतु गोविन्दो नरो नारायणस्तथा ममास्तु सर्वदुःखानाम् प्रशमो याचनाद्धरेः शान्ताः समस्ता रोगास्ते ग्रहाः सर्वविषाणि च
भूतानि च प्रशम्यान्तु संस्मृते मधुसूदने एतत्समस्तरोगेषु भूतग्रहभयेषु च अपामार्जनकम् शस्त्रम् विष्णुनामाभिमन्त्रितम् एते कुशा विष्णुशरीरसम्भवाः जनार्दनोऽहम् स्वयमेव चागतः हतम् मया दुष्टमशेषमस्य स्वस्थो भवत्वेष यथा वचो हरेः शान्तिरस्तु शिवम् चास्तु प्रणश्यत्वसुखम् च यत् स्वास्थ्यमस्तु शिवम् चास्तु दुष्टमस्य प्रशाम्यतु यदस्य दुरितम् किञ्चित् तत्क्षिप्तम् लवणार्णवे स्वास्थ्यमस्तु शिवम् चास्तु ऋषिकेशस्य कीर्तनात् एतद्रोगादिपीडासु जन्तूनाम् हितमिच्छता विष्णुभक्तेन कर्तव्यम् अपामार्जनकम् परम् अनेन सर्वदुष्टानि प्रशमम् यान्त्यसंशयः सर्वभूतहितार्थाय कुर्यात्तस्मात् सदैव हि कुर्यात्तस्मात् सदैव ह्योम् नम इति इदम् स्तोत्रम् परम् पुण्यम् सर्वव्याधिविनाशनम् विनाशाय च रोगाणाम् अपमृत्युजयाय च इदम् स्तोत्रम् जपेच्छान्तः कुशैः सम्मार्जयेच्छुचिः व्याध्यपस्मारकुष्ठादि पिशाचोरगराक्षसाः तस्य पार्श्वम् न गच्छन्ति स्तोत्रमेतत्तु यः पठेत् वाराहम् नारसिंहम् च वामनम् विष्णुमेव च स्मरन् जपेदिदम् स्तोत्रम् सर्वदुःखोपशान्तये कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।